कृष्णं वन्दे जगद्गुरुं यः सम्पूर्णजगतः गुरुः मार्गदर्शकः ज्ञानदाता च तस्मै श्रीकृष्णाय नमो नमः। गीतानुसन्धानाय भवतां सर्वेषां स्वागतम्। गीतापुस्तकस्य उद्घाटनात् प्राक् सामान्यतः सर्वेषां मुद्रितभगवद्गीतापुस्तकानां मुखपुटे एकं चित्रं भवति। गीतोपदेशः इत्येव प्रसिद्धं चित्रं तत्। तस्मिन् चित्रे रथे अर्जुनः रथी, श्रीकृष्णः सारथिः, तथा च श्रीकृष्णः उपदेशकरूपेण दृश्यते। अर्जुनः शस्त्राणि अधः संस्थाप्य विनम्रः भूत्वा श्रद्धया उपदेशान् गृह्णन् उपविष्टो दृश्यते। अस्य गूढार्थः कः? चित्रस्थः रथ एव अस्माकं शरीरम्। अर्जुन एव शरीरस्थः जीवात्मा, अर्थात् जीवात्मानः वयम् एव रथिनः। अयं रथी पुरुषः विपद्भिः ग्रस्तः, विपदां सम्मुखीकरणं तथैव तासां निवारणं च स एव कुर्यात्। परन्तु मोहात् दिङ्मूढः दुःखितश्च सः मार्गदर्शनम् अपेक्षते। रथस्य प्रचालकः सारथिः स्वयं श्रीकृष्णपरमात्मा। समस्तस्य विश्वस्य मूलकारणत्वस्य, शुद्धज्ञानस्य, विवेकशक्तेः च प्रतीकः सारथिः श्रीकृष्णः। श्रीकृष्णः अस्माकम् अन्तर्वाणी। यदा वयम् अस्माकम् आन्तरिकं विवेकवचनं दिव्याम् अन्तर्वाणीं श्रोतुं सिद्धाः भवेम, तदैव भगवद्गीतायाः आरम्भः भवति।